इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसाद उपाध्यायः। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी रूसदेशे आयोज्यमानं पूर्वी आर्थिक मञ्चस्य सत्रं आभासीय माध्यमेन सम्बोधितवान्। वित्तमन्त्री निर्मला सीतारमणः नवदेहल्यां वित्तीय स्थिरता विकासश्च परिषदः चतुर्विंशतितमस्य उपवेशनस्य अध्यक्षतां कुर्वन्ती अस्ति। कोर्बेवैक्स इत्याख्यम् एकम् अन्यमपि कोविड प्रतिरोधी सूच्यौषधं निरीक्षणद्वयानन्तरं DCGI इत्यनया संस्थया मान्यता प्रदत्ता। आराष्ट्रे 67 कोटि 9 लक्षाधिकानि कोविड सूच्यौषधीनि जनेभ्यः प्रदत्तानि। स्वस्थतामिति च वरिवर्ध्य 97.45% जाता। कदाचित् अफगानिस्ताने तालिबानस्य राजनीतिक प्रमुखः मुल्ला वरादरः नवघटितस्य सर्वकारस्य नेतृत्वं निभालयिष्यति। अपि च क्रीडावार्तासु पैरालम्पिक क्रीडाकुम्भे उन्नतोच्छलन क्रीडायां प्रवीणकुमारः रजतपदकं विजितवान्। अविनी लखेड़ा च 50 मीटरात्मके लक्ष्यभेदन क्रीडायां कांस्यपदकं विजितवती। क्रीडामन्त्री अनुराग ठाकुरः चतुर्णां पैरालम्पिक क्रीडायाः पदकधातृणां क्रीडकाणां सम्मानम् अकरोत्। अन्ते क्रिकेट क्रीडायां लंदन नगरस्य ओवल क्रीडांगणे चतुर्थ निकष स्पर्धायाः द्वितीये दिने भारतीय दलं क्रीडति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड मसूरणं अवश्यं स्वीकुर्वन्तु, असावधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानता अपि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी रूसदेशे आयोज्यमानं पूर्वी आर्थिक मञ्चस्य सत्रं आभासीय माध्यमेन सम्बोधितवान्। प्रधानमन्त्री उक्तवान् यत् ऊर्जायाः क्षेत्रे भारत रूसयोः सहभागित्वं विश्वस्तरीये ऊर्जा विपण्यां स्थिरताम् आनेतुं शक्ष्यति। पूर्वी आर्थिक मञ्चस्य पूर्ण सत्रं सम्बोधयन् श्रीमोदी उक्तवान् यत् भारत रूसौ गगनयान कार्यक्रमद्वारा आन्तरिक्षीय अन्वेषणे सहभागिनौ स्तः। उभौ देशौ अन्ताराष्ट्रिय व्यापार वाणिज्याय उत्तरी समुद्री मार्गस्य उद्घाटनाय अपि सहभागिनौ भविष्यतः। प्रधानमन्त्री उक्तवान् यत् भारत रूसौ अनेकासु परियोजनासु मिलित्वा कार्यं कुर्वन्तौ स्तः। प्रधानमन्त्री एतस्य अपि उल्लेखं कृतवान् यत् राष्ट्रस्य सर्वातिबृहत्तमं जलपोतस्थानकं मझगाम डॉक लिमिटेड इत्याख्यं विश्वस्य कतिपयानां महत्वपूर्णानां वाणिज्यिक पोतानां निर्माणाय रूसदेशस्य ज्वेज्दा इति वाणिज्यिक संघेन सह सहभागित्वं करिष्यति। श्रीमोदी रूसस्य सुदूरपूर्वाणां क्षेत्राणां विकासाय राष्ट्रपतिनः पुतिनस्य दृष्टिकोणस्य प्रशंसां कृतवान्। सः उक्तवान् यत् भारतदेशः एतस्य स्वप्नस्य साकारीकरणे रूसदेशस्य एकः विश्वसनीयः सहभागी भविष्यति। प्रधानमन्त्री उक्तवान् यत् 2019तमे वर्षे यदा सः मञ्चस्य उपवेशने सहभागितायै व्लादिवोस्तोकम् अगच्छत् तस्मिन्नेव समये तेन सुदूरपूर्वनीतेः क्रियान्वयनाय भारतीयस्य संकल्पस्य घोषणा कृता आसीत्। तेन व्लादिवोस्तोक नामकं स्थानं यूरेशिया प्रशान्तयोः संगमस्थलम् इति उक्तम्। श्रीमोदी उक्तवान् यत् भारतीय सभ्यतायां संगमस्य विशेष महत्वमस्ति, यस्य भावः भवति नदीनां जनानां विचाराणां च संगमः इति। वित्तमन्त्री निर्मला सीतारमणः नवदेहल्यां वित्तीय स्थिरता विकासश्च परिषदः चतुर्विंशतितमस्य उपवेशनस्य अध्यक्षतां कुर्वन्ती अस्ति। अयं कार्यक्रमः विज्ञानभवने आयोज्यते। एतस्मिन् कार्यक्रमे वित्तमन्त्रालयस्य वरिष्ठाः अधिकारिणः अपि उपस्थिताः सन्ति। कोर्बेवैक्स इत्याख्यम् एकम् अन्यमपि कोविड प्रतिरोधी सूच्यौषधं निरीक्षणद्वयानन्तरं DCGI इत्यनया संस्थया मान्यता प्रदत्ता।
औषधमिदं पञ्चवर्षतः अष्टादश वर्ष वयमितेभ्यः बालेभ्यः युवभ्यश्च हितकारी भविष्यति। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। आराष्ट्रे 67 कोटि नवलक्षाधिकानि कोविड सूच्यौषधीनि जनेभ्यः प्रदत्तानि। स्वस्थतामिति च वरिवर्ध्य 97.45% जाता। ह्यः एव 74,84,000 जनाः सूच्यौषधं लब्धवन्तः। एतन्मध्ये एव 45,000 च नूतनानि प्रकरणानि अपि पुष्टिंगतानि। साम्प्रतं यावत् 20,00,000+3 कोटि जनाः स्वस्थीभूताः। विगतास् 24 होरास् 16,66,000 च परीक्षणानि जातानि। राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च साम्प्रतं यावत् 65 कोटितः अपि अधिकानि सूच्यौषधीनि केन्द्रप्रशासनद्वारा निःशुल्कतया उपलब्धीकारितानि। 20,00,000+1 कोटि सूच्यौषधीनि च शीघ्रतया एव प्रेषयिष्यन्ते। स्वास्थ्यमन्त्रालयेन उक्तं यत् 4,36,00,000 च सूच्यौषधीनि राज्यानां केन्द्रशासितप्रदेशानां च पार्श्वे सम्प्रत्यपि सन्ति अवशिष्टानि। अफगानिस्तान देशे सर्वकारस्य गठनात्मकी प्रक्रिया बलवती अस्ति। कदाचित् अफगानिस्ताने तालिबानस्य राजनीतिक प्रमुखः मुल्ला बरादरः नवघटितस्य सर्वकारस्य नेतृत्वं निभालयिष्यति। राइटर्स इत्याख्यया वार्ता संघानुसारी मुल्ला अब्दुल गनी बरादरस्य सहयोगिनौ भविष्यतः शेर मोहम्मद अब्बास इस्तेनक जई, तालिबानस्य संस्थापकस्य मुल्ला उमरस्य पुत्रः मुल्ला मोहम्मद याकूबः च। मुल्ला बरादरः तालिबानस्य संस्थापक सदस्येषु एकः अस्ति। सः 2010 वर्षे पाकिस्तानस्य कराची नगरे सुरक्षाबलैः निगृहीतः आसीत्। वार्ता समूहानुसारि एतत् प्रकाशित वक्तव्यमस्ति यत् अफगानिस्तानस्य बलात् निग्रहणस्य सप्ताहद्वयानन्तरं तालिबानस्य नूतनस्य सर्वकारस्य गठनस्य संभावना दरीदृश्यते। एतन्मध्ये तालिबानीनाम् अहमद मसूदस्य अनुयायी भटानां मध्ये पंजशीर घाट्यां संघर्षः चलायमानः अस्ति। विदेशमन्त्री सुब्रह्मण्यम जयशंकरः उक्तवान् यत् भारतदेशः हिन्द प्रशान्त क्षेत्र विषये यूरोपीय संघस्य 27 सदस्यै सह चर्चां करिष्यति। सः अद्य क्रोएशिया देशस्य विदेशमन्त्रिणा सह द्विपक्षीय चर्चां करिष्यति। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अद्यारभ्य स्लोवेनिया क्रोएशिया डेनमार्क इति देशत्रयस्य चतुर्दिवसीय यात्रायाम् अस्ति। स्लोवेनिया भारतस्य यूरोपीय संघस्य सदस्य राष्ट्राणां विदेशमन्त्रिणाम् अनौपचारिक उपवेशने भागं ग्रहीतुम् आमन्त्रितवान् आसीत्। डॉ जयशंकरः यूरोपीय संघस्य सदस्य देशानां विदेशमन्त्रिभिः सह परस्पर हितमालक्ष्य चर्चां चर्चितवान्। स्लोवेनिया वर्तमाने यूरोपीय संघ परिषदः अध्यक्षः अस्ति। क्रोएशियायाः स्वकीयायां यात्रायां श्वः जयशंकरः क्रोएशियायाः विदेशमन्त्रिणा गॉर्डन ग्रिलिक रेडमैन इत्यनेन सह चर्चिष्यति। एतन्मध्ये विदेशमन्त्रिणा अफगानिस्तान विषयम् आलक्ष्यापि अन्यैः विदेशमन्त्रिभिः सह स्वचिन्ता प्रकटिता। क्रीडामन्त्री अनुराग ठाकुरः चतुर्णां पैरालम्पिक क्रीडायाः पदकधातृणां क्रीडकाणां सम्मानम् अकरोत्। क्रीडकाश्च आसन् सुमित अन्तिलः देवेन्द्र झांझरियाः योगेश कथुनियाः शरद कुमारश्च। एते क्रीडकाः पैरालम्पिक क्रीडास् टोक्यो नगरे पदकानि विजितवन्तः। नवदेहल्यां च युव क्रीडा विभागयोः मन्त्री अनुराग ठाकुरः एतेषां सम्मान कार्यक्रमः आयोजितवान्। एते क्रीडकाः देशस्य गौरवं वर्धितवन्तः इति च मन्त्रिणा उक्तम्। एतस्मिन् एव क्रीडाकुम्भे उन्नतोच्छलन क्रीडायां प्रवीणकुमारः रजतपदकं विजितवान्। अवनी लखेडा च कांस्यपदकं विजितवती 50-मीटरात्मके लक्ष्यभेदन क्रीडायां। क्रिकेट क्रीडायां च लंदनस्य ओवल क्रीडांगणे चतुर्थ निकष स्पर्धायाः द्वितीये दिने भारतीय दलं क्रीडति। एतस्यां श्रृंखलायां उभौ देशौ एकैकम् अंकं धृत्वा समान स्थानभाजकौ स्तः। इति वार्ताः।